अनंतरे कलोके द्रौवाद्यमूर्तिके भद्रवती भद्रकंडे अष्टमी वर्तमान व्यवहारिक चांद्रमानोदिमन्ना श्री विश्वामित्र संवत्सरे उत्तरायणे शेषिर ऋतु माघमासे शुक्रपक्षे तृतीयायं तदवासरः वासरस्य वासरे ध्येयवासरे सुवर्णचत्रे सुवर्णचत्रे यावन् गुणविशेष विशिष्टायां त्रिमान् दुर्गा गोत्रात् वस्तत् उడిచి మీదకి పెట్టి రెండు చెవులు కూడా పట్టుకొని మీ గోత్రం మీ పేరు అదే భర్త పేరు మీ పేరు పిల్లల పేరు కూడా చెప్పుకోండి కుడిచి రెండు చెవులు కూడా పట్టుకోండి కుడిచి మీరు సరిచింది పట్టుకొని నమస్కారం చేసుకోండి సహ కుటుంబస్య శ్యామస్థైర్య విజయత్తం విమానం अहं भो अभिवादये यजमानस्य जन्मनक्षत्रवसात्तुं यजमानस्य धर्मार्थकामि मोक्षं चतुर्विध बलपुरुषार्थं श्रीर्मे भजतों अलक्ष्मीर्मे नसतों मनसः कामवाकुतिं वाचस्सवतीमहि भावर्धनोऽहम् अवरतविजयः रोहन्तु सर्वबीजान् यवब्रह्म त्रिशोधिः पद्मप्रिये पद्मनि पद्महस्ते पद्मालये पद्मनाभामेश्वरीं दासी बुद्धमध्यमर्तान् लोकैकदीपाङ्कुराण्यत्रीं गौरी नारायण नमोऽस्तुते ॐ शान्तिः त्रागं सहमान मुग्रमग्रगं हुवेम परमस्वदस्तात् सनपद्दुर्गान् विस्वाक्षामम् अतिदुर्दाच्छामग्निं रत्नोक्षकमेच्छो सनाता अग्रेत होतागभ्यायते आयङ्गौ श्रद्धा व्राजते वाक्पदज्ञाय सत्रे बहद्विः अश्य प्राणादपाञ्चरोद्रवते सावित्री अनन्देवे महङ्गीं ॐ शान्तिः हरिः ॐ त्रगं सदत्तं निजक्रमे विष्णुश्चप्त विष्णु सूर्योऽसि विष्णु द्रवणमस्ति वैष्णवस्य विष्णवे त्वां तदत्र विवाहमभिः एदं चक्रमे त्रेधा समूढमत्यपाकं कुरेः त्रिपदा विष्णोर्घोषाः ततो धर्मानुधार्यन् यबोधाग्रवं सत्सविन्धते विष्णार्य परमं बलगम् ॐ शान्तिः ॐ नमो शिवाङ्गृतदाङ्कुर्माः गुमुर्हन्तिगतं दिव्येन वसात्वाग्रसहस्रपदामसि यदा न सूतुनाशतं यासते हत्यशिवः परात्ता भगवा भुवाः अवतत्कं छात्रासते सदे दिशे सज्जानामुखावसमाभवाः दक्षिणावते मृडयत्सकञ्जस्ने जम्भे ददामि त्रयंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकवे बन्धनान् मुख्योर्मुख्यमामृतातुं मृतवे स्वाहा प्राणानां शान्तिः सत्यो जातं ब्रह्म नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि व्रतं वदिष्यामि सत्यं वदिष्यामि तन्मान् मवद तद्वक्तात्मं सा महासानः यस्त्रमन्ते पृथिव्या विष्णुदेवत्तं परमदिव्यक्रमे पृथिव्या सप्तदामभिः इदमशक्रमे त्रेधा समूढमस्यपाकं सुरेः शिवशान्ति ब्राह्मणशान्तिश्शान्तिर्वस्सशान्तिश्शान्तिः आदर्शविदमात्रे नमः अहिंसा स्वरूपाय नमः ओम भक्तरक्षण तत्पराय नमः कृष्णनिग्रहाय नमः निष्कलाय नमः सर्वसंपदाय नमः दारिद्र्यध्वंसने नमः त्रिकाल ज्ञान संपन्नाय नमः लीलामानुष विग्रहाय नमः विष्णुवत्त संहारिकाय नमः ओम सुगुणरत्नाय नमः सहज संपन्नाय नमः विश्वरूपदार्थिकाय नमः निष्कमाय नमः सर्वसौभाग्यप्रदाय नमः धर्मसंस्थापनाय नमः नित्यदेवताय नमः नित्यवैभवाय नमः सर्वविमुक्ताय नमः श्रेष्ठाय नमः श्रीयुताय नमः ओम निरंजनाय नमः प्रमोदे जय वासवांबा देवती की जय वासवांबिका की जय वासवांबिका देवता की जय ओम नीराजम जय वासवांबा देवता की